शांति शांति तीक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तस्तीक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवत्ससम् अगाधत्सगुंहिताया उपनिषदुं व्याख्यास्यात्माम् इति मामगासगुंहिताः एव वेदामगासगुंहिता व्याख्याता वेदा सन्धीयते प्रजया ब्रह्मवत्सतेन अन्नाद्येन सुवर्गेण लोकेन यत्सन्दधां ऋषभो विश्वरूपः योग्योदमृतात् सम्बभूव समेन्द्रो मेधातरायन्तु सर्वतः स्वाहा प्रतिवेशोषि माहि प्रमापद्यत्वात् भूर्भुवस्सुवरिति वा एतास्तिस्रो व्याहृतयः नासामुखस्मैतां चतुर्थीं महासमस्य प्रवेदयते माहिते तद्ब्रह्म स आत्मा अंगान्यन्या देवताः सुवरिति यजोगुंसि मगैः ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते ऊरिति वै प्राणः उभ इत्यभानः सुवरिति व्यानः मगैद्यन्नाम् अन्नेन वाव सर्वे प्राणा महीयन्ते आवायेताशतस्रश्चतुष्टाः चतस्रश्चतस्रो व्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च नमस्य स्वाध्याय प्रवचने च नमस्य स्वाध्याय प्रवचने च नमस्य स्वाध्याय प्रवचने च अग्निस्य स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अजितयस्य स्वाध्याय प्रवचने च मानुषं च स्वाध्याय आयुक्ताः अनुष्ठा धर्मकामाः स्युः यदा तेषु वर्तेरन् तदा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदो उपनिषद् एष धनुशासनम् एवमुपादितव्यम् एवमुपैतदुपाख्यम् तन्नो मित्रः संवरुणः तन्नो भवत्वर्यमा तन्न इन्द्रो